प्रपद्ये शरणमनुदिनं दीनबन्धुं मुकुन्दं नैर्गुण्ये संनिविष्टं पथि परमपदं बोधयन्तं मुनीनां भस्माभ्यङ्गं जटाभिः सुललितमुकुटुं दिक्पटं दिव्यरूपं सह्याद्रौ नित्यवासम् प्रमुदितमलं सद्गुरुं चारुशीलम् अनसूयात्रिसम्भूतो दत्तात्रेयो दिगम्बरः स्मर्तृगामी स्वभक्ताना मुद्धर्ता भव सङ्कटात् दरिद्रविप्रग्रेहेयः शाकं भुक्तोत्तमश्रियम् तदौ श्री दत्तदेवः स दारिद्र्या त्रीपदोऽवतु दुरीकृत्यपिशाचार्तिं जीवयित्वामृतं सुतं यो भूदभीष्टदः पातु स जीवयामास भर्तारं मृतं स चाहि मृत्युः मृत्युं जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु अत्रैरात्मप्रदानेन यो मुक्तो भगवान् ऋणात् दत्तात्रेयं तमीशानां नमामि ऋणमुक्तये यपेच्छोकमिमदं देव पितृषिपुं नृणापहं सो नृणो दत्तकृपया परं ब्रह्मादिगच्छति अत्रिपुत्रो महातेज दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते नमस्ते भगवान् देव दत्तात्रेयजगत्रेवो सर्वमाधाप्रशमनं कुरुशान्तिं प्रयच्छमि जनपातकनाशना नमो नित्यं तुभ्यं मे वरदो भव श्रीविष्णोरवतारोऽयं दत्तात्रेयो दिगम्बरः मालाकमण्डलुचूला डमरुशङ्कचक्रधृक् नमस्ते शारदा देवि सरस्वतीमतिप्रदे वसत्त्वं मम जिह्वाग्रे सर्वविद्याप्रदा भवा दत्तस्तोत्रमिदं दिव्यं सर्वसङ्कटनाशनम् प्रत्यगम् द्वादशा वृत्ति लभेत् मण्डलं भक्तियुक्तेन पटे स्तोत्रम् जितेन्द्रियः सज्जसिद्धिमवाप्नोति सर्वकार्याणि साधयेत् दत्तात्रेयप्रपञ्चे शरणमनुदिनं दीनबन्धुं मुकुन्दं नैर्गुण्ये संनिविष्टं पथि परमपदं बोधयन्तं मुनीनां भस्माभ्यङ्गं जटाभिः सुललितमुकुटं दिक्पटं दिव्यरूपं सह्याद्रौ नित्यवासम् प्रमुदितमलं सद्गुरुं चारुशीलम् अनसूयात्रिसम्भूतो दत्तात्रेयो दिगम्बरः स्मर्तृगामी स्वभक्ताना मुद्धर्ता भव सङ्कटात् दरिद्रविप्रग्रेहेयः शाकं भुक्त्वो श्रियम् ददौ श्री दत्तदेवः स दारिद्र्यात्रीपदोऽवतु जीवयित्वा जीवयित्वामृतं सुतं यो भूदभीष्टदः पातु स नः जीवयामासभर्तारं मृतं स चाहि मृत्युः मृत्युं जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु अत्रैरात्मप्रदानेन यो मुक्तो भगवान् नृणात् दत्तात्रेयं तमीशानां नमामि ऋणमुक्तये जपेच्छोकमिमदं देव पितृशिपुं नृणापहं सो नृणो दत्तकृपया परं ब्रह्मादिगच्छति अत्रिपुत्रो महातेज दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते नमस्ते भगवान् देव दत्तात्रेयजयत्रेवो सर्वमाधाप्रशमनं कुरुशान्तिं प्रयच्छमि अनसूयासुतश्रीशजनपातकनाशनादिगम्बरनमो नित्यं तुभ्यं मे वरदो भव श्रीविष्णोरवतारोऽयं दत्तात्रेयो दिगम्बनः माला कमण्डलुचूला डमरुशङ्खचक्रधृक् नमस्ते शारदा देवी सरस्वतीमतिप्रदे वसत्त्वं मम जिह्वाग्रे सर्वविद्याप्रदा भवा दत्तस्तोत्रमिदं दिव्यं सर्वसङ्कटनाशनम् प्रत्यहं द्वादशा वृत्ति लभेत् मण्डलं भक्तियुक्तेन पटे स्तोत्रं जितेन्द्रियः सद्यसिद्धिमवाप्नोति सर्वकार्याणि साधयेत् दत्तात्रेयप्रपद्ये शरणमनुदिनं दीनबन्धुं मुकुन्दं नैर्गुण्ये संनिविष्टं पथि परमपदं बोधयन्तं मुनीनां भस्माभ्यङ्गं जटाभिः सुललितमुकुटं दिक्पटं दिव्यरूपं सह्याद्रौ नित्यवासम् प्रमुदितमलं सद्गुरुं चारुशीलम् अनसूयात्रिसम्भूतो दत्तात्रेयो दिगम्बरः स्मर्तृगामी स्वभक्ताना मुद्धर्ता भव सङ्कटात् दरिद्रविप्रग्रेहेयः शाकं भुक्तोत्तमश्रियम् दतौ श्री दत्तदेवः स दारिद्र्या त्रीपदोऽवतु जीवयित्वा जीवयित्वामृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत् जीवयामासभर्तारं मृतं स चाहि मृत्युः मृत्युं जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु अत्रैरात्मप्रदानेन यो मुक्तो भगवान्नणात् दत्तात्रेयं तमीशानां नमामि ऋणमुक्तये जपेच्छोकमिमदं देव पितृक्षिपुं नृणापहम् सो नृणो दत्तकृपया परं गच्छति अत्रिपुत्रो महातेज दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते नमस्ते भगवान् देव दत्तात्रेयजगत्प्रभो सर्वमाधाप्रशमनम् पुरुशान्तिं प्रयच्छमि अनसूयासुतश्रीशजनपातकनाशना जनपातकनाशन नमो नित्यं तुभ्यं मे रदो भव श्रीविष्णोरवतारोऽयं दत्तात्रेयो दिगम्बरः मालाकमण्डलुचूला डमरुशङ्कचक्रधृक् नमस्ते शारदा देवी सरस्वतीमतिप्रदे वसत्त्वं मम जिह्वाग्रे सर्वविद्याप्रदा भवा दत्तस्तोत्रमिदं दिव्यं सर्वसङ्कटनाशनम् प्रत्यहं द्वादशा वृत्ति लभेत् मण्डलं भक्तियुक्तेन पटे स्तोत्रम् जितेन्द्रियः सज्जसिद्धिमवाप्नोति सर्वकार्याणि साधयेत् दत्तात्रेयप्रपद्ये शरणमनुदिनं दीनबन्धुं मुकुन्दं नैर्गुण्ये संनिविष्टं पथि परमपदं बोधयन्तं मुनीनां भस्माभ्यङ्गं जटाभिः सुललितमुकुटं दिक्पटं दिव्यरूपं सह्याद्रौ नित्यवासम् प्रमुदितमलं सद्गुरुं चारुशीलम् अनसूयात्रिसम्भूतो दत्तात्रेयो दिगम्बरः स्मर्तृगामी स्वभक्ताना मुद्धर्ता भव सङ्कटात् दरिद्रविप्रग्रेहेयः शाकं भुक्तोत्तमश्रियम् ततो श्री दत्तदेवः स दारिद्र्या त्रीपदोऽवतु दुरीकृत्यपिशाचार्तिं जीवयित्वामृतं सुतं यो भूदभीष्टदः पातु स नः जीवयामास भर्तारं मृतं स चाहि मृत्युः मृत्युं जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु अत्रैरात्मप्रदानेन यो मुक्तो भगवान् ऋणात् दत्तात्रेयं तमीशानां नमामि ऋणमुक्तये यपेच्छोकमिमदं देव पितृषिपुं नृणापहं सो नृणो दत्तकृपया परं गच्छति अत्रिपुत्रो महातेज दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते नमस्ते भगवान् देव दत्तात्रेयजगत्रेवो सर्वमाधाप्रशमनं कुरुशान्तिं प्रयच्छमि अनसूयासुतश्रीश जनपातकनाशना नमो नित्यं तुभ्यं रदो भव श्रीविष्णोरवतारोऽयं दत्तात्रेयो दिगम्बरः माला कमण्डलुचूला नमस्ते शारदा देवी सरस्वतीमतिप्रदे वसत्त्वं मम जिह्वाग्रे सर्वविद्याप्रदा भवा दत्तस्तोत्रमिदं दिव्यं सर्वसङ्कटनाशनम् प्रत्यगम् द्वादशा वृत्ति मीप्सितार्थपलं लभेत् मण्डलं भक्तियुक्तेन पटे स्तोत्रम् जितेन्द्रियः सज्जसिद्धिमवाप्नोति सर्वकार्याणि साधयेत् दत्तात्रेयप्रपञ्चे शरणमनुदिनं दीनबन्धुं मुकुन्दं नैर्गुण्ये संनिविष्टं पथि परमपदं बोधयन्तं मुनीनां भस्माभ्यङ्गं जटाभिः सुललितमुकुटं दिक्पटं दिव्यरूपं सह्याद्रौ नित्यवासम् प्रमुदितमलं सद्गुरुं चारुशीलम् अनसूयात्रिसम्भूतो दत्तात्रेयो दिगम्बरः स्मर्तृगामी स्वभक्ताना मुद्धर्ता भव सङ्कटात् दरिद्रविप्रग्रेहेयः शाकं भुक्त्वो श्रियम् ददौ श्री दत्तदेवः स दारिद्र्यात्रीपदोऽवतु जीवयित्वा जीवयित्वामृतं सुतं यो भूदभीष्टदः पातु स नः जीवयामास भर्तारं मृतं स चाहि मृत्युः मृत्युं जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु अत्रैरात्मप्रदानेन यो मुक्तो भगवान् ऋणात् दत्तात्रेयं तमीशानां नमामि ऋणमुक्तये जपेच्छोकमिमदं देव पितृषिपुं नृणापहं सो दत्तकृपया परं ब्रह्मादिगच्छति अत्रिपुत्रो महातेज दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते नमस्ते भगवान् देव दत्तात्रेयजयत्रेवो सर्वमाधाप्रशमनं कुरुशान्तिं प्रयच्छमि अनसूयासुतश्रीशजनपातकनाशनादिगम्बरनमो नित्यं तुभ्यं मे वरदो भव श्रीविष्णोरवतारोऽयं दत्तात्रेयो दिगम्बनः माला कमण्डलुचूला डमरुशङ्खचक्रधृक् नमस्ते शारदा देवी सरस्वतीमतिप्रदे वसत्त्वं मम जिह्वाग्रे सर्वविद्याप्रदा भवा दत्तस्तोत्रमिदं दिव्यं सर्वसङ्कटनाशनम् प्रत्यहम् द्वादशा वृत्ति लभेत् मण्डलम् भक्तियुक्तेन पटे स्तोत्रम् जितेन्द्रियः सद्यसिद्धिमवाप्नोति सर्वकार्याणि साधयेत् दत्तात्रेयप्रपद्ये शरणमनुदिनं दीनबन्धुं मुकुन्दं नैर्गुण्ये संनिविष्टं पथि परमपदं बोधयन्तं मुनीनां भस्माभ्यङ्गं जटाभिः सुललितमुकुटं दिक्पटम् दिव्यरूपम् सह्याद्रौ नित्यवासम् प्रमुदितमलं सद्गुरुं चारुशीलम् अनसूयात्रिसम्भूतो दत्तात्रेयो दिगम्बरः स्मर्तृगामी स्वभक्ताना मुग्धर्ता भव सङ्कटात् दरिद्रविप्रग्रेहेयः शाकं भुक्तोत्तम ददौ श्री दत्तदेवः स दारिद्र्यात्रीपदोऽवतु जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानबुद्धिकृत् जीवयामासभर्तारं मृतं स चाहि मृत्युः मृत्युं जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु अत्रैरात्मप्रदानेन यो मुक्तो भगवान् ऋणात् दत्तात्रेयं तमीशानां नमामि ऋणमुक्तये जपेच्छोकमिमदं देव पितृषिपुं नृणापहं सो नृणो दत्तकृपया परं ब्रह्मादिगच्छति अत्रिपुत्रो महातेज दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते नमस्ते भगवान् देव दत्तात्रेयजगप्रेवो सर्वमाधाप्रशमनं पुरुशान्तिं अनसूयासुतश्रीश अनसूयासुतश्रीशजनपातकनाशनादिगम्बर नमो नित्यं तुभ्यं रदो भवा। श्रीविष्णोरवतारोऽयं दत्तात्रेयो दिगम्बरः मालाकमण्डलुचूला डमरुशङ्खचक्रधृक् नमस्ते शारदा देवी सरस्वतीमतिप्रदे वसत्वं मम जिह्वाग्रे सर्वविद्याप्रदा भवा तत्तस्तोत्रमिदं दिव्यं, सर्वसङ्कटनाशनम् प्रत्यहं द्वादशा वृत्ति मीप्सितार्थपलं लभेत् मण्डलं भक्तियुक्तेन पटे स्तोत्रम् जितेन्द्रियः सद्यसिद्धिमवाप्नोति सर्वकार्याणि साधयेत् సంకటనాశనదత్తస్తోత్ర సంపూర్ణం